ஸ்ரீமத் மூன்றாம் அய கர்மோக அர்ஜுனாச்சியேத் நே மதிர்ஜன்தி கர்மகோம் நியோஜயசி கேச்சவியாமிச்சே நேவியேனி மோகைய சீவமே தேகம் வத நித்தியகம் ஆன श्रीभगवान्वाचा लोकेऽस्मिन् त्विपिता निष्ठा पुरा प्रोक्ता मया न ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्यं पुरुसोक्ष्णुते न स संन्यसना देवसिद्धिं समधिगच्छति न हि गच्छित् क्षणमपि जादुदिष्टत्यकर्म कृत् कार्यते ह्यवसत्कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य ययास्ते मनसा स्मरन् इन्द्रियार्तान् विमूढात्मा मिथ्यासारक्ष उच्यते यस्विन्द्रियाणि मनसा नियम्यारपतीर्जुन कर्मेन्द्रियैकर्मयोगमसक्तस् मसक्तक्स मसत्त, विशिष्यते नियतं गुरुकर्मत्वं कर्मण्यायोग्यकर्मणः शरीरयात्रापि च शरीरयात्रापि च ते न प्रसिद्धे तकर्मणः कर्मणः यज्ञातात् कर्मणोऽन्यत्र लोगोऽयं कर्मबन्धनः तदर्थं कर्म, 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 कर्म कौन्तेयमुक्तसङ्कचमाचर सह यज्ञात् प्रजाक् सृष्ट्वा पुरो प्रजापतिः अनेन प्रसविष्यत्व मेषवोऽस्विष्टकामधुक् देवान् भावयदानेन देधे भावयन्तु वग परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान्वो हान्हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्था न प्रदायैभ्यो यो भुङ्क्ते स्तेन एव सह यज्ञशिष्टासिनत्सन्तो मुच्यन्ते सर्वकिल्पिषैः पुञ्जते पुञ्जन्ते ते त्वघं बापा ये पसन्ध्यात्मकारणात् अन्नाद्भवन्ति भूतानि बर्जन्या तन्न सम्भवग यज्ञाद्भवति भर्जन्यो यज्ञकर्मसमुद्भवः कर्मब्रह्मोद्भवं विद्धि ब्रह्मक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तय देहयः रामो मोघं पातस जीवति यस् यस्वात्मरधिरेव स्यादात्मतृप्तच्च मानवग आत्मन्येव सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृते नार्थो गच्छ गच्छन् न चास्य सर्वभूतेषु कक्षिदत्तव्यपाश्रयः तस्मात् असक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषग कर्मणैव हि कर्मणैव हि संसिद्धि मास्तिथा जनकादयः लोहसङ्क्रहमेवापि सम्पच्यन् कर्तुमर्हसि यत्यदा सरदि श्रेष्ठस्तत्तदेवेतरो जनग तयत्प्रमाणं कुरुते लोगस्तदनुवर्तते न मे पातास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदिह्यं न जादुकर्मण्यतन्द्रितग मम वर्मानुवर्धन्ते उचिते युरी में लोगा नगुरियां कर्मचे तकम संकरस्य चकरता स्यां मुपाखण्यामी मांग सक्ता कर सक्ता कर मन्य विद्वांसो यता वंती भारत कुर्यात् विद्वांस्तथा सक्तशिकीर्षुल्लोकसङ्ग्रहं न बुद्धिभेदं जनयेतज्ञानां कर्मसङ्ख्यां दोषयेत्सर्वकर्माणि विद्वान्युक्तसमाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वज अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोगो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढात् सज्जन्ते गुणकर्मसु तान् कृत्स्नविधो मन्थान् कृत्स्नविन्न विचालयतु मयि सर्वाणि कर्माणि संयस्यात्यात्मसेत्तसा निराचिर्निर्ममो भूत्वा युध्यस्व विकतच्वरग ये मे मतमिदं नित्यमनुदिष्टन्ति मानवाः श्रद्धावन्तो न सु मुच्यन्ते तेऽपि कर्मभिः एद्वेदप्यसु नानुदिष्टन्ति मे मतं सर्वज्ञानविमूढांस्तान् विधि सदृशं चेष्टते स्वस्यां प्रकृते ज्ञानवानपि प्रकृतिं याति भूतानि निग्रहं निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्याति रागद्वेषौ व्यवस्थितौ तयोर्नवसमाहचेत्तौ ह्यस्य परिवंतीनो श्रेयांस पधर्मो विगुणः परधर्मान् स्वनुष्ठिताः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन वाचः अदकेन प्रयुक्तो यं पापं चरति पुरुषः अनिश्चन अविवाश्नीयः भला दिवनियोजितः श्री भगवानुवाचः कामयेश क्रोधयेश रजोगुणसमुद्भवः मगाचनो महापापाविद्येन मिघवैलिनं तूमेनाव्रियते वह्निर्यतादर् सोमलेन च यतोल्भ्येनावृतो गर्भस्ततादेनेतमाब्दमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतेर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरदर्शभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाचनम् इन्द्रियाणि पराण्याहुरिन्द्रियेऽप्यः परं मनग मनसस्तु परा बुद्धिर्यो बुद्धे परदस्तु सग एवं बुद्धिः परं बुद्ध्वा संस्तप्यात्म अनमात्मना जहि चत्रुं महाबाहो कामरूपं दुरासदम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायगा